तृतीय स्कंदः अथ द्वात्रिंशोऽध्यायः 32nd chapter from श्लोका 1. कपिल उवाच अथ यो गृहमेधिया धर्मानेवावसन् गृहे काममर्थं च धर्मान् स्वान् यो विभूय विपर्तितान् तचापि भगवद्धर्मात् काममूढः पराङ्मुखः यजते क्रतुभिर्देवान् श्रद्धयान्वितः तच्छ्रद्धया क्रान्तमतिः पितृदेवव्रतः पुमान् गत्वा चान्द्रमसं लोकम् सोमपः पुनरेष्यति यदा चाहीन्द्रशय्याय श्वेतेनन्दासनो हरिः तदा लोकालयं यान्ति प्रयेते गृहमेधिना स्वधर्मान् दुह्यन्ति वीराः कामार्थहेतवे निस्सङ्गान्यस्तकर्माणः प्रशान्ता शुद्धचेतसः निवृत्तिधर्मनिरता निर्ममा निरहङ्कृताः स्वधर्माख्येन
सत्त्वेन परिशुद्धेन चेतसा यद्वारेण ते यान्ति पुरुषं विश्वतो मुखम् परावरेशं प्रकृतिम् अस्योत्पत्त्यन्त भावनम् विपरार्धावसानेयः प्रलयो ब्रह्मणस्तुते तावदध्यासते लोकम् परस्य परचिन्तकाः स्वाम्भोनलानिलवियन् मन इन्द्रियार्थ भूतादिभिः परिवृतं प्रतिसज्जिः स्युः अव्याकृतं विशति यर्हि गुणत्रयात्मा कालं पराख्यमनुभूय परस्वयंभू एवं परेत्य भगवन्तमनुप्रविष्टा ये योगिनो जितमनसो विरागाः तेनैव साकममृतं पुरुषं पुराणम् ब्रह्म प्रधानं वयन्त्यगताभिमानाः अथतं सर्वभूतानां पद्मेषु कृतालयम्
शरणम् रजभावेन भामिनी आद्यस्थिरचरा आद्यस्थिरचरा वेदगर्भस्य हर्षिभिः योगेश्वरै कुमाराद्यैः सिद्धैर्योगप्रवर्तकैः भेददृष्ट्याभिमानेन निस्सङ्गेनापि कर्मणा कर्तृत्वात् सगुणं ब्रह्म पुरुषं पुरुषर्षभम् संसृत्य पुनः काले कालेन ईश्वरमूर्तिना जाते गुणव्यतिकरे यथा पूर्वं प्रजायते ऐश्वर्यं पारमेष्ठ्यं च एति धर्म विनिर्मितम् निषेव्य पुनरायान्ति पुनर्व्यतिकरे सति हेतु इहासक्त मनसः कर्मसु श्रद्धयान्विताः कुर्वन्ति अप्रतिषिद्धानि नित्यान्यपि च कृत्स्नशः रजसा कुण्ठमनसः
कामात्मानो जितेन्द्रियाः पितॄन् अनुदिनम् गृहेषु अभिरताशयाः त्रैवर्गिकास्ते पुरुषाः विमुखा हरिमेधसः कथायां कथनीयो विक्रमस्य मधुद्विषः नूनं दैवेन विहता ये चाच्युतकथा सुधाम् हित्वा शृण्वन्त्य सद्गाथाः परीशमिव विद्भुजः दक्षिणेन पथार्यं नः त्रिलोकं व्रजन्ति ते प्रजामनुप्रजायन्ते श्मशानान्तक्रिया कृतः ततस्ते क्षीणसुकृताः पुनर्लोकमिमं सति पतन्ति विवशा देवैः सद्यो विभ्रंशितोदयाः तस्मात् त्वं सर्वभावेन भजस्व परमेष्ठिनम् तद्गुणाश्रयया भक्त्या भजनीय पदाम्बुजम् वासुदेवे भगवती भक्ति योग
प्रयोजितः जनयत्याशु वैराग्यम् ज्ञानं यद् ब्रह्मदर्शनम् यदास्य चित्तमर्थेषु कामेषु इन्द्रियवृत्तिभिः न विगृह्णाति वैषम्यम् प्रियम् अप्रियमित्युत तदैव आत्मनात्मानं निस्सङ्गं समदर्शनम् हेयोपादेयरहितम् आरूढं पदमीक्षते ज्ञानमात्रं परं ब्रह्म परमात्मेश्वरः पुमान् विश्वादिभिः पृथक् भावैः भगवानेक ईयते एतावानेव योगेन समग्रे नेह योगिनः उच्यतेऽभिमतो ह्यर्थः यदसङ्गस्तु कृत्स्नशः ज्ञानमेकं पराचीनैः इन्द्रिये ब्रह्म निर्गुणम् अवभात्यर्थरूपेण भ्रान्त्या शब्दादिधर्मिणा यथा महानहं रूपः त्रिदृक्
पञ्चविधः स्वराट् एकादशविधः तस्य अपुरण्डं जगत्यतः एतद्वै श्रद्धया भक्त्या योगाभ्यासेन नित्यशः समाहितात्मा निस्सङ्गः विरक्त्या परिपश्यति श्री हरये नमः।